Hare Krishna, everyone. Kulasekara Alvar's Mukundamala Stotram. We are learning. We have completed 46 verses. Today we will commence the 47th verse. Repeat after me. Shrimat श्रीमत् Nama नाम नाम Prochya प्रोच्य प्रोच्य Narayana Akhyam नारायण आख्यम नारायणाख्यम् Ke Na Prapuhu येन येन प्राप्तुः प्राप्तुः Vanchitam वाञ्छितम् वाञ्छितम् Papinaha पापिनः पापिनः Api अपि अपि Naha आनः आनः Purvam पूर्वम् पूर्वम् Vak वाक् वाक् Pravritta प्रवृत्ता प्रवृत्त्या Na Tasmin न न तस्मिन् तस्मिन् Tena तेन Praptam प्राप्तं प्राप्तं Garbha गर्भ गर्भ Vasa वास वास Adi आदि आदि Dukkham. दुःखम् दुःखम् Line by line. Shriman Prochya Narayanakhyam श्रीमन्नाम श्रीमन्नाम प्रोच्य प्रोच्य नारायणाख्यम् नारायणाख्यम् Kena Prapurvanchitam Papinopi येन येन प्रापुर्वाञ्छितं प्राप्नुर्वाञ्छितं पापिनोऽपि पापिनोऽपि Ha na Purvam Vak Pravritta Na Tasmin आनपूर्वं वाक् प्रवृत्ता पूर्वं न तस्या न न तस्मिन् तस्मिन् Tasmims अगर लिखा होगा तो भी that is the last word. Therefore, we have to pronounce the root word tasmin and not as tasmins. Okay. Tena praptam garbhavasadi dukkham. तेन तेन प्राप्तं प्राप्तं गर्भवासादि गर्भवासादि दुःखम् दुःखम् दो लाइन. श्रीमन नाम प्रोच्य नारायणाख्यम केन श्री प्राप्नुर्वाञ्छितं पापिनोऽपि श्रीमन्नाम श्रीमन्नाम प्रोच्य प्रत्य नारायणाख्यम् नारायणाख्यं तेन तेन प्राप्नुर्वाञ्छितं प्रवञ्चितं पापिनोऽपि पापिनोऽपि हान पूर्वं वाक् प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादि दुःखम्. पूर्वं पूर्वं प्रवृत्ता वाक्प्रवृत्त्या न तस्मिन् तस्मिन् तेन प्राप्तं तेन प्राप्तं गर्भवासादि दुःखम् गर्भवचादि दुःखम् पूरा श्लोक. श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितं पापिनोऽपि हान पूर्वं वाक् प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादि दुःखम्. श्रीमन्नाम प्रच्य नारायणाख्यं नारायणाख्यम् केन तेन प्रापुर्वाञ्छितं प्रापुर्वञ्चितं पापिनोऽपि पापिनोऽपि आनपूर्वं वाक् न आनपूर्वं प्रवृत्ता न वाक्प्रवृत्तानास्मिन् तस्मिन् तेन तेन प्राप्तं प्राप्तं गर्भवासादि गर्भवचादि दुःखम् जनरली इसमें मिस्टेक नहीं है, लेकिन
कमा कहाँ इंसर्ट करना है, हर जगह में चेंज होता है। तो एडिट करने के लिए इस डॉक्यूमेंट में नोट करके रखना कहाँ कमा डालना है। एटलीस्ट इंग्लिश वर्जन में तेन प्राप्तम के बाद कमा होगा। कम से कम इसके आगे और इसके पहले कभी भी बताए तो उसको नोट करते जाना एज फार एज कमा इज कंसर्न इन द सुप्रभातम ट्यून, जहाँ जहाँ जो भी श्लोक है, बिकॉज इन ईच श्लोका द पॉज इज डिफरेंट, और बाद में हम भूल जाएंगे और वी मे मेक मिस्टेक्स। चलो ट्रांसलेशन, ट्रांसलेशन दिखाना माता जी। Are you all able to see the translation fully? अच्छा, अभी अभी मुझे दिख रहा है थोड़ा वो ये हो गया। What a person, even if most sinful, has ever said aloud the blessed name Narayana and failed to fulfill his desires. But we, alas, never used our power of speech in that way. And so we had to suffer such miseries as living in a womb. टून में सीखेंगे हर एक लाइन। श्रीमन्नाम प्रोच्य नारायणाख्यम श्रीमन्नाम श्रीमन्नाम प्रोच्य नारायणाख्यम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितं पापिनोऽपि प्रापुर्वाञ्छितं पापिनोऽपि केन प्राप्नुर्वाञ्छितं पापिनोऽपि केन प्रापुर्वाञ्छितं पापिनोऽपि स्थानपूर्वं वाक् प्रवृत्ता न तस्मिन् पूर्वं वाक्प्रवृत्तासस्मिन् हानपूर्वं वाक् प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखम् तेन प्राप्तं गर्भवासादिदुःखम् तेन प्राप्तं गर्भवासादिदुःखम् तेन प्राप्तं गर्भवासादिदुःखम् दो लाइन। श्रीमन्नाम प्रोच्य नारायणाख्यम केन प्रापुर्वाञ्छितं पापिनोऽपि केन प्रापुर्वाञ्छितं श्रीमन्नाम प्रोच्य नारायणाख्यम केन प्रापुर्वाञ्छितं पापिनोऽपि तेन प्रापुर्वाञ्छितं हानपूर्वं वाक् प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखम्
पूर्वं वक्त्रविज्ञानतस्मिन् तेन प्राप्तं गर्भवशादिदुःखम् हान पूर्वं वाक् प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखम् पूर्वं वक्त्रविज्ञानतस्मिन् तेन प्राप्तं गर्भवशादिदुःखम् पूरा श्लोक श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितं पापिनोऽपि हान पूर्वं वाक् प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखम् श्रीमन्नाम प्रोच्य नारायणाख्येन प्रापुर्वाञ्छितं गर्भवासादिदुःखम् One more time. श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितं पापिनोऽपि हान पूर्वं वाक् प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखम् श्रीमन्नाम प्रोच्य नारायणाख्यं नारायणाख्येन प्रापुर्वाञ्छितं पापिनोऽपि पूर्वं वाक् प्रवृत्ता प्रविज्ञानतस्मिन् प्राप्तं येन प्राप्तं गर्भवशादिदुःखम् गर्भवासादिदुःखम् सूत्र नंबर 48 ध्यायन्ति ध्यायन्ति ये विष्णु ये विष्णुं विष्णुम् क्या हो गया एनी मिस्टेक नहीं अनंतम अनन्तं अनन्तं अव्ययम अव्ययम् कृत हृत् पद्म पद्मा मध्ये मध्ये सततम सततं व्यवस्थितम व्यवस्थितं समाहितानां समाहितानां सतत सतत अभय अभय प्रदम प्रदं ते यान्ति ते यान्ति सिद्धिं सिद्धिं परमां तु परमां वैष्णवीं वैष्णवीं लाइन बाय लाइन श्लोका देखेंगे ध्यायन्ति ये विष्णुम् अनन्तम् अव्ययम् ध्यायन्ति ये विष्णुम् विष्णुम् अनन्तम् अनन्तम् अव्ययम् अव्ययम् कृत्पद्म मध्ये सततं व्यवस्थितम् पद्ममध्ये व्यवतं सततं व्यवस्थितं समाहितानां सतताभयप्रदम् समाहितानां सतताभयप्रदम् जिन्हें ये शब्द डिफिकल्ट लग रहा है दे हैव टू से सतत अभय प्रदम ओके
ते यान्ति सिद्धिं परमां तु वैष्णवीम् ते ते यान्ति यान्ति सिद्धं सिद्धिं परमां परमां तु तु वैष्णवीम् वैष्णवीम् ध्यायन्ति ये विष्णुम् अनन्तम् अव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् ध्यायन्ति ये ध्यायन्ति ये विष्णुम् विष्णुम् अनन्तमव्ययम् अनन्तमव्ययम् हृत्पद्ममध्ये हृत्पद्ममध्ये सततं सततं व्यवस्थितम् व्यवस्थितम् समाहितानां सतताभयप्रदम् ते यान्ति सिद्धिं परमां तु वैष्णवीम् समाहितानां समाहितानां सतताभयप्रदम् सतताभयपदम् ते यान्ति ते सिद्धिं यान्ति परमां सिद्धिं तु परमां वैष्णवीम् वैष्णवीम् प्लीज टेक केयर टू elongate satata. ठीक है, otherwise sata, if you say satata bhayapradam, meaning will change. It is abhaya, satata bhayapradam. You have to elongate that. Okay, now full shloka. ध्यायन्ति ये विष्णुम् अनन्तम् अव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतताभयप्रदम् ये ते यान्ति सिद्धिं परमां तु वैष्णवीम् ध्यायन्ति ध्यायन्ति ये विष्णुम् विष्णुम् अनन्तमव्ययम् अनन्तमव्ययम् हृत्पद्ममध्ये सततं हृत्पद्ममध्ये सततं व्यवस्थितम् व्यवस्थितम् समाहितानां समाहितानां सतताभयपदम् ते यान्ति सिद्धिं प्रदम् ते परमां तु यान्ति सिद्धिं वैष्णवीम् परमां तु वैष्णवीम् का ट्रांसलेशन देखें. The unlimited and infallible Vishnu, who is always present within the lotus of the heart, grants fearlessness to those who fix their intelligence upon him. The devotees who meditate on him will reach the supreme perfection of the Vaishnavas. Line by line signaling. ध्यायन्ति ये विष्णुम् अनन्तम् अव्ययम् ध्यायन्ति ये ये विष्णुम् विष्णुम् अनन्तम् अनन्तम् अव्ययम् ध्यायन्ति ये विष्णुम् अनन्तम् अव्ययम् ध्यायन्ति ये ध्यायन्ति ते विष्णुम् विष्णुम् अनन्तम् अव्ययम् अनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् हृत्पद्ममध्ये हृत्पद्ममध्ये सततं सततं व्यवस्थितम् व्यवस्थितम् हृत्पद्ममध्ये सततं व्यवस्थितम् हृत्पद्ममध्ये सततं व्यवस्थितम् व्यवस्थितम् समाहितानां सतत अभयप्रदम् समाहितानां समाहितानां सतत सतताभयप्रदम् अभयप्रदम् समाहितानां सतत अभयप्रदम् समाहितानां सतत सतताभयप्रदम् अभयप्रदम् ते यान्ति सिद्धिं परम ते यान्ति सिद्धिं परमां तु वैष्णवी ते यान्ति सिद्धिं परमां तु वैष्णवीम् वैष्णवीं elongate करना. ते यान्ति सिद्धिं परमां तु वैष्णवीम् ते यान्ति सिद्धिं परमां तु वैष्णवीम् दो लाइन. ध्यायन्ति ये विष्णुम् अनन्तम् अव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम्
ध्यायन्ति विष्णुम् ध्यायन्ति ते विष्णुम् अनन्तम् अव्ययम् अनन्तमव्ययम् शततम् मध्ये सततम् व्यवस्थितम् व्यवस्थितम् ध्यायन्ति ये विष्णुम् अनन्तम् अव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् ध्यायन्ति विष्णुम् अनन्तम् अनन्तमव्ययम् अव्ययम् हृत्पद्ममध्ये मध्ये सततं सततं व्यवस्थितम् व्यवस्थितम् समाहितानां सतत अभयप्रदम् ते यान्ति सिद्धिं परमां तु वैष्णवीम् समाहितानां शततमव्यक्तदम् यान्ति सिद्धिं परमां वैष्णवीम् परमां तु वैष्णवीम् समाहितानां सतत अभयप्रदम् ते यान्ति सिद्धिं परमां तु वैष्णवीम् समाहितानां अभयप्रदम् यान्ति सिद्धिं परमां पूरा श्लोक ध्यायन्ति ये विष्णुम् अनन्तम् अव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतत अभयप्रदम् ते यान्ति सिद्धिं परमां तु वैष्णवीम् ध्यायन्ति ये विष्णुम् अनन्तम् अव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां अभयप्रदम् यान्ति सिद्धिं परमां तु वैष्णवी ध्यायन्ति ये विष्णुम् अनन्तम् अव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतत अभयप्रदम् ते यान्ति सिद्धिं परमा तु वैष्णवीम् अनन्तम् अव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतत अभयप्रदम् यान्ति सिद्धिं परमां वैष्णवीम् परमां तु वैष्णवी Verse number 49. Yes, he will. It's too big. झाडून चांगलं ते परवा Right. Tat तत् तत् tvam त्वं prasida प्रसीद bhagavan भगवन् kuru कुरु mayi मयि anathe अनाथे vishnu विष्णु kripam कृपां parama परम karunikaha कारुणिकः खलु खलु त्वं त्वं संसार संसार सागर सागर निमग्नं निमग्नम् अनंत अनन्त दीनं दीनम् उद्धर्तुम् उद्धर्तुम् अर्हसि अर्हसि हरे हरे पुरुष
उत्तमः पुरुष पुरुषोत्तमः उत्तमः तत् त्वं प्रसीद भगवन् कुरु मय्यनाथे तत् तत्त्वं तत्त्वं प्रसीद भगवन् प्रसीद कुरु भगवन् कुरु मय्यनाथे मय्य अनाथे विष्णो कृपां परम कारुणिक खलु त्वम् विष्णो परम कृपां परम कारुणिक कारुणिक खलु त्वम् खलु त्वम् संसार सागर निमग्नम् अनंत दीनम् संसार सागर निमग्नम् अनंत अनन्तदीनम् दीनम् उद्धर्तुम् अर्हसि हरे पुरुषोत्तमोऽसि उद्धर्तुम् अर्हसि हरे हरे पुरुषोत्तमोऽसि पुरुषोत्तमो दो लाइन तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परम कारुणिक खलु त्वम् तत्त्वं प्रसीद त्वं भगवन् कुरु प्रसीद भगवन् मय्यनाथे कुरु मय्यमनाथे विष्णु विष्णु कृपा परम कारुणिक खलु कारुणिक खलु त्वम् संसार सागर निमग्नम् अनंत दीनम् उद्धर्तुम् अर्हसि हरे पुरुषोत्तमोऽसि संसार संसार सागर सागर निमग्नम् निमग्नम् अनन्तदीनम् अनन्तदीनम् उद्धर्तुम् उद्धर्तुम् अर्हसि हरे पुरुषोत्तमोऽसि पुरुषोत्तमोऽसि पूरा श्लोक तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परम कारुणिक खलु त्वम् संसार सागर निमग्नम् अनंत दीनम् उद्धर्तुम् अर्हसि हरे पुरुषोत्तमोऽसि तत्त्वं प्रसीद प्रसीद भगवन् कुरु भगवन् कुरु मय्यनाथे मय्य विष्णु अनाथे विष्णु परम कृपा कारुणिक परम कारुणिक खलु त्वम् संसार सागर संसार निमग्नम् सागर अनन्तदीनम् निमग्नम् अनन्तदीनम् अर्हसि हरे हरे पुरुषोत्तमोऽसि पुरुषोत्तमोऽसि श्लोका का ट्रांसलेशन देखेंगे O Supreme Lord, O Vishnu, you are the most compassionate. So now please show me your favor and bestow your mercy upon this helpless soul. O unlimited Lord, kindly uplift this wretch who is drowning in the ocean of material existence. O Lord Hari, you are the Supreme Personality of Godhead. ये श्लोक ट्यून में अगले क्लास में लेंगे। आज सीखा हुआ दोनों श्लोक 47, 48 एक बार मेरे से पारायण होगा, ध्यान से सुनना। श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितं पापिनोऽपि हानपूर्वं वाक् प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादि दुःखम् 48 ध्यायन्ति ये विष्णुम् अनन्तम् अव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतत अभयम्
अभयप्रदम् ते यान्ति सिद्धिं परमां तु वैष्णवीम्. Repeat after me. Hare Krishna, Krishna Krishna, Hare Hare, Hare Hare Krishna, Krishna, Krishna Hare Krishna, Krishna, Krishna Krishna, Krishna Krishna, Hare Hare Hare. Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Hare Krishna, Rama, Hare Hare Rama, Rama,